शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम्। सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयम् अष्टादशाध्यायस्य भगवद्गीतायाः अष्टादशाध्यायस्य अन्तिमश्लोकान् पठामः। तत्र द्विसप्ततितमश्लोकः अस्माभिः पूर्वकक्षायां दृष्टः। कच्चिदेतत् श्रुतं पार्थ त्वया एकाग्रेण चेतसा कच्चित् अज्ञानसम्मोहः प्रणष्टस्ते धनञ्जय इति श्रीकृष्णः अर्जुनं पृच्छति। अर्थात् यावत् वक्तव्यम् आसीत् तावत् पर्यन्तं तावत् उक्तवान्। यत् यत् करणीयमस्ति यत् अर्जुनेन करणीयमस्ति तद् उक्तवान्। अनन्तरं च फलमपि शास्त्रसम्प्रदायमपि उक्तवान्। सम्प्रदायः कः? न तपस्काय न भक्ताय न च अशुश्रूषवे वक्तव्यं न च मां यो अभ्यसूयति इति शास्त्रसम्प्रदायमपि उक्तवान्। अनन्तरं च अध्यापकः यः कश्चित् अस्य शास्त्रस्य अध्यापकः भवति तस्य किं फलं भवति। एवमेव अस्य शास्त्रस्य श्रोता भवति खलु, तस्मै श्रोतुः किं फलं भवति। एवमेव अध्येष्यते च इमं धर्मं सङ्ग्रामम् आवयोः ज्ञानयज्ञेन यः कश्चित् श्रद्धया शृणोति श्रद्धया अध्ययनं करोति गीताशास्त्रस्य अध्ययनं करोति तस्य किं फलम् इत्युक्ते ज्ञानयज्ञेन तेन अहम् इष्टः अहम् आराधितः ज्ञानयज्ञेन अहम् आराधितः भवेयम् इत्यपि उक्तवान्। अनन्तरम् अर्जुनेन सम्यक् अवगतं वा न वा इति प्रश्नः। शिष्यः सम्यक् अवगतवान् वा न वा इति आचार्येण प्रष्टव्यः खलु। सम्यक् अवगतं वा कश्चित् सन्देहः वर्तते संशयः वर्तते वा इति प्रष्टव्यं खलु। तदेव पृष्टवान्। कच्चिदेतत् त्वया एकाग्रेण चेतसा श्रुतं वा अज्ञानसम्मोहः तव अज्ञानसम्मोहः प्रणष्टः इत्युक्ते सम्पूर्णरीत्या नष्टः अभवद्वा तव मोहः नष्टः अभवद्वा न वा इति पृष्टवान्। इदानीम् अर्जुनेन वक्तव्यमस्ति। अर्जुनेन समाधानं वक्तव्यमस्ति। मया सम्यक् श्रुतम् अवगतं मया इति वक्तव्यमस्ति। तदेव अग्रिमश्लोके इत्युक्ते 3सप्ततितमश्लोके इदानीं 3सप्ततितमश्लोकः अस्माभिः द्रष्टव्यः इदानीं। श्रीनिवास कृपया पठतु। तथैवाचार्य। अर्जुन उवाच नष्टो मोहस्मृतिर्लब्ध्वा स्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। अर्जुन उवाच नष्टः मोहः स्मृतिः लब्धा त्वत्प्रसादात् मया हे अच्युत इति सम्बोधनं। स्थितः अस्मि गतसन्देहः इति एक एव शब्दः। अर्थात् निर्गतः सन्देहः यस्मात् स गतसन्देहः। अहं करिष्ये वचनं तव इति। इदानीं किं वाक्यं किमस्ति? मम मोहः नष्टः स्मृतिः लब्धा। किमपि नष्टं किमपि लब्धं। किं नष्टम् इत्युक्ते मोहः नष्टः किं लब्धम् इत्युक्ते स्मृतिः लब्धा इति। द्वयोर्मध्ये सम्बन्धः कः इति पूर्वमपि द्वितीयाध्यायं वयं स्मरामः चेत् द्वितीयाध्यायस्य 63तमश्लोकः एवमस्ति। किं क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति इति। स्मृतिभ्रंशः क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः अर्थात् स्मृतिभ्रंशः इति। क्रोधः कथं भवति? काम एष क्रोध एष। कामक्रोधयोः मध्ये भेदः नास्ति। काम एव क्रोधरूपेण परिणमति इति वयं जानीमः। कामः एव क्रोधरूपेण परिणमति इति खलु वयं पश्यामः लोके अपि। एवं क्रोधात् भवति सम्मोहः। अर्जुनस्य कामः कः आसीत्?
एते सर्वे मम मनुष्याः मम जनाः अहमेतेषां मम इते इति शङ्कराचार्याणां भाष्यमेवमासीत् मम इते अहमेतेषाम् इति तस्य मोहः आसीत् सः मोहः इदानीं नष्टः तस्मात् मोहात् मोहवशात् किं जातम् इत्युक्ते अर्जुनस्य धर्मः विस्मृतः आसीत् आत्मज्ञानं प्राक् तस्य नासीत् परन्तु इदानीम् आत्मज्ञानं लब्धम् इति गम्यते कथं घण्टाद्वयश्रवणेन आत्मज्ञानं लभ्यते वा इति प्रश्नः अन्यः तत्तु अन्येषां विषये अध्यापकः अपि अन्यः अत्र अध्यापकः अपि विशिष्टः श्रोता अपि विशिष्टः अध्यापकः अपि साक्षात् श्रीकृष्णः परमात्मा एव अर्जुनः अपि योग्यः पुरुषः अधिकारी एव परन्तु अन्येषां जनानां एवं भवति वा न वा इति न वक्तुं शक्नुमः परन्तु साक्षात् भगवान् वदति इति कारणात् सः आत्मज्ञानं लब्धवान् इत्येव स्वीकर्तव्यं भवति शङ्कराचार्याः अपि एवमेव लिखितवन्तः अन्ये व्याख्याकाराः अपि एवमेव लिखितवन्तः अतः अस्माभिः सर्वैरपि स्वीकरणीयं भवति इदानीं श्रवणानन्तरं तस्य न केवलं शास्त्रज्ञानम् अपि तु आत्मज्ञानं लब्धम् आत्मज्ञानं लब्धमिति अङ्गीकर्तव्यमस्ति तदेव सः वदति मोहः यावत्पर्यन्तं वसति तावत्पर्यन्तं स्मृतिः न भवति स्मृतिः इत्युक्ते कीदृशी का स्मृतिः न केवलं धर्मविषया स्मृतिः अपि तु आत्मविषया स्मृतिः इति शङ्कराचार्याः लिखन्ति आत्मतत्त्वविषया इति लिखन्ति स्मृतिः इत्युक्ते आत्मतत्त्वविषया स्मृतिः अर्थात् मनुष्यः देहेन्द्रियादि सङ्घातेन सह तादात्म्यं प्राप्य देहेन्द्रियसङ्घातः अस्ति खलु देहेन्द्रियसङ्घातेन सह तादात्म्यं प्राप्य अयं देहः अहं सो अण्ड् सो अहम् एतावान् धनवान् गुणवान् पण्डितः इत्यादि अहङ्कारः वर्तते खलु अहं प्रत्ययः वर्तते खलु कस्मात् कारणात् भवति इत्युक्ते मोहकारणादेव भवति मोहकारणादेव अनात्मनि आत्मबुद्धिः भवति इति खलु सिद्धान्तः अनात्मनि आत्मबुद्धिः भवति आत्मनि अनात्मबुद्धिः भवति इति अनात्मनि आत्मबुद्धिः इत्युक्ते शरीरेन्द्रियसङ्घातः इत्युक्ते अनात्मा तस्मिन् आत्मबुद्धिः अहम् एतदस्मि इति आत्मबुद्धिः वर्तते खलु इदानीं ज्ञानानन्तरं किं भवति ज्ञानानन्तरं स्मृतिः भवति स्मृतिः इत्युक्ते इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतत् सर्वमपि क्षेत्रम् अहं क्षेत्रज्ञः अहं ज्ञाता अहं ज्ञानस्वरूपः इति ज्ञानं प्राप्नोति खलु मनुष्यः ज्ञानानन्तरं किं भवति इत्युक्ते शरीरेन्द्रियसङ्घातेन सह तादात्म्यं त्यजति तादात्म्यं जहाति एवं भवति एवं नष्टः मोहः कस्मात् कारणात् इत्युक्ते अज्ञानकारणात् मोहः भवति पूर्वश्लोके अपि श्रीकृष्णेन उक्तम् अज्ञानसम्मोहः इति उक्तवान् अज्ञानसम्मोहः इत्युक्ते अज्ञाननिमित्तं सम्मोहः निमित्तः सम्मोहः इति अज्ञाननिमित्तः सम्मोहः इति एवम् इदानीम् अज्ञानकृतः सम्मोहः नष्टः अर्थात् यावत्पर्यन्तं मनुष्यः बाह्यविषयेषु प्रसक्तः भवेत् तादात्म्यबुद्ध्या प्रसक्तः भवेत् मम एतत् प्राप्तव्यं मया अयं प्राप्तव्यः इति यावत्पर्यन्तं चिन्तयति तावत्पर्यन्तं मनुष्यः बद्धो भवति यदा यथा वयं कठोपनिषदि पश्यामः अस्माकम् इन्द्रियाणि सर्वाण्यपि बहिरेव तेषां व्यापारः वर्तते किं कश्चित् धीरः प्रत्यगात्मानवशः पराञ्चि खानि इत्युक्ते इन्द्रियाणि पराञ्चि खानि व्यतृणत् स्वयंभूः एवं अस्माकं क्रियेटर् वर्तते खलु अस्माकं सृष्टिकर्ता एवं कृतवान् किं तस्मात् परां पश्यति न अन्तरात्मन् न पश्यति इति कश्चित् धीरः प्रत्यगात्मानमैक्षत् इति कश्चित् धीरः प्रत्यगात्मानं पश्यति अक्षति इत्युक्ते पश्यति इति पश्यति आवृत्तचक्षुः अमृतत्वमिच्छन् इति कठोपनिषदि मन्त्रः वर्तते खलु एवं यावत्पर्यन्तम् अस्माकं बाह्यदृष्टिः भवति तावत्पर्यन्तम् आत्मज्ञानं न भवति कश्चित् धीरः इत्युक्ते बुद्धिं सम्यक् गृह्णाति इति धियं बुद्धिवृत्तिं गृह्णाति इति अर्थः तत्र भाष्ये वयं दृष्टवन्तः कश्चित् धीरः एव कश्चित् श्रद्धावान् मनुष्यः कश्चित् तपस्वी
कश्चित् शास्त्राध्ययनं करोति, सम्यक् शास्त्राध्ययनं करोति, वैराग्याभ्यासमपि करोति। अनेन तेन किं भवति? तेन सः आत्मज्ञानम् इत्युक्ते तेन तत्र प्रत्यगात्मनि पश्यति। प्रत्यगात्मानम् आत्मनि न प्रत्यगात्मानं पश्यति। कश्चित् धीरः इदमिदानीम् उक्तवान् पराञ्चिकानि यत्र न स्वयंभूः तस्मात् परां पश्यति नान्तरात्मन् कश्चित् धीरः प्रत्यगात्मानम् ऐक्षत् आवृतचक्षुः अमृतत्वमिच्छन् इति। एवम् आत्मतत्त्वविषया बुद्धिः अर्थात् अहं ब्रह्मास्मि इति बुद्धिः अथवा ज्ञानं जातम् इति तत्र ज्ञातव्यम्। अनन्तरं किं त्वत्प्रसादात् मया अच्युत त्वत्प्रसादात् कथं कस्मात् कारणात् लब्धम् इत्युक्ते भगवतः प्रसादात् एव। भगवतः प्रसादः नास्ति चेत् आत्मज्ञानं न प्राप्नोति मनुष्यः इति। भगवतः प्रसादात् इदानीम् अर्जुनाय साक्षात् लब्धः भगवतः प्रसादः। साक्षात् भगवता एव सन्देशः दत्तः, भगवता एव उपदेशः दत्तः। अत एव भगवतः प्रसादकारणं दिव्यं ददामि ते चक्षुः इत्यपि श्रीकृष्णः उक्तवान् खलु। दिव्यं ददामि ते चक्षुः इति। यद्यपि ज्ञानमिति चक्षुषा न द्रष्टुं शक्यते, ज्ञानं बुद्ध्या एव ज्ञातुं शक्यते खलु। ज्ञानम् इत्युक्ते बुद्ध्या एव अस्माकं ज्ञानं भवति। परन्तु अत्र पश्य मे योगमैश्वरम् इत्यपि श्रीकृष्णः उक्तवान्। दिव्यं ददामि ते चक्षुः इत्युक्तवान्। एवं दिव्यचक्षुः इत्युक्ते ज्ञानमेव। तत्र दिव्यचक्षुः इत्युक्ते न तु सम् स्पेशल् एक्विप्मेण्ट् इति न चिन्तनीयं। तत्र भाष्ये अपि वयं दृष्टवन्तः दिव्यचक्षुः इत्युक्ते विविक्तदृष्टिः इति। विविक्तदृष्टिम् अहं ददामि इति। विविक्तदृष्टिः इति फिगरेटिव् लक्षण स्वीकरणीया तत्र। एवं त्वत्प्रसादात् भगवतः प्रसादात् अर्जुनेन ज्ञानं लब्धम्। इदानीं कथा अर्जुनस्य स्थितिः कीदृशी इत्युक्ते स्थितोऽस्मि गतसन्देहः। अहम् इदानीं स्थितः अस्मि, युद्धे स्थितः अस्मि, सम्यक् स्थितः। गतसन्देहः निर्गतः, सर्वे संशयाः निर्गताः। शङ्कराचार्याः किं लिखन्ति अत्र विद्यते हृदयग्रन्थिः इति। आत्मस्मृतिश्च लब्धा यस्याः लाभात् सर्वः हृदयग्रन्थीनां विप्रमोक्षः इति। हृदयग्रन्थयः भवन्ति खलु। हृदयग्रन्थि इत्युक्ते अहं मम इत्यादि कामक्रोधलोभादयः एव हृदयग्रन्थयः। अस्माकं मनसि अस्माकम् अन्तःकरणे ग्रन्थयः इव वर्तन्ते। एते सर्वे एतास् ग्रन्थयः स्त्रीलिङ्गशब्दः इति मन्ये। तत्र ग्रन्थयः इव वर्तन्ते ते सर्वे। अतः तेषां सर्वेषां ग्रन्थीनां विप्रमोक्षः ग्रन्थिभेदनमिति। विद्यते हृदयग्रन्थिः छिद्यन्ते छिन्न संशयाः इत्यपि तत्र वर्तते। विद्यते हृदयग्रन्थिः इत्यपि कठोपनिषदि अपि वर्तते, मुण्डकोपनिषदि अपि वर्तते इति मन्ये। एवम् अहं गतसन्देहः, संशयः नास्ति, छिन्न संशयः। इदानीं किम् आत्मा किम् अनात्मा इत्यस्मिन् विषये न कश्चित् संशयः अस्ति इति। स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। अहं तव वचनं करिष्ये। इदानीं किं तव वचनं करिष्ये इत्युक्ते अत्र कश्चित् प्रश्नः वर्तते। ज्ञानी कश्चित् अर्जुनः ज्ञानी अभवत् चेत् तदानीं किं करणीयं? सर्वकर्मसन्न्यासः करणीयः खलु। यद्यपि ज्ञानिनां कर्म न भवति तथापि लोकसङ्ग्रहार्थं कर्माणि कर्तुं शक्नोति। तदेव यथा जनक श्रुपति इत्यादयः राजर्षयः भूत्वा अपि कर्माणि कृतवन्तः। एवमेव अर्जुनः अपि ज्ञानानन्तरमपि अर्थात् ज्ञानप्राप्तेः अनन्तरमपि लोकसङ्ग्रहार्थं कर्माणि कर्तुम् इदानीम् उद्युक्तः इति अत्र अस्माभिः स्वीकरणीयम्। लोकसङ्ग्रहार्थं यदा ज्ञानी कर्माणि करोति तस्य कर्माणि कीदृशानि भवन्ति? कर्म आभासः इति। कर्माभासः इत्युक्ते तदेव अकर्म इत्यपि कथ्यते खलु। कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः इति श्लोकः वर्तते। सः श्लोकः अस्माभिः सम्यक् मनसि स्थापनीयः। कर्मणि अकर्म यः पश्येत् अकर्मणि च कर्म यः इति। इत्येवं करिष्ये वचनं तव। इदानीं यद्यपि अर्जुनेन किमपि प्राप्तव्यं नास्ति,
ज्ञानी ज्ञानी भूत्वा इदानीं कर्माणि करोति। अर्जुनेन किमपि स्वस्य कृते प्राप्तव्यं किमपि नास्ति। एवं पूर्वकक्षायाम् एकः प्रस्तावः मया कृतः, अनुगीतायाः प्रस्तावः कृतः खलु। तदानीम् अहं न स्मृतवान् अनुगीताविषये। अनन्तरम् अनुगीता अपि मया एकवारं पठिता। अनुगीता अपि श्रीकृष्णः एव वदति, अनुगीता अपि अर्जुनाय श्रीकृष्णः एव वदति। परन्तु अस्यां भगवद्गीतायां काचित् प्रणाली वर्तते, काचित् प्रणाली वर्तते इत्युक्ते अर्जुनेन किं करणीयम्, अर्जुनेन इत्युक्ते मनुष्येण स्वधर्माचरणं कथं करणीयं, स्वधर्माचरणसमये अपि ज्ञानाधिकारी भवितुं किं करणीयम्। यद्यपि अहं स्वधर्मम् आचरामि, तथापि यदि ज्ञानमार्गे प्रवेष्टव्यं चेत् किं मया करणीयं, कथं मया कर्माणि करणीयानि इत्यपि। एवं निष्कामकर्म, अनन्तरं च ज्ञानयोगः, आत्मसंयमयोगः इत्यादीनि सर्वाण्यपि सोपानक्रमेण उक्तवान् खलु। भक्तिः भक्तिः इत्यादीनि सर्वाण्यपि, सगुणभक्तिः निर्गुणभक्तिः इत्यादीनि सर्वाण्यपि गुणातीतत्वं प्राप्तव्यम् इत्यादीनि सर्वाण्यपि सोपानक्रमेण, सोपानप्रदर्शन रूपेण उक्तवान् खलु। परन्तु अनुगीतायाम् एवं न भवति। अनुगीतायां बहवः विषयाः तत्र समीकृत्य उक्ताः। तत्र न केवलं साक्षात् श्रीकृष्णः वदति, परन्तु आख्यायिकारूपेण वदति। अहमिदानीं सम्यक् तस्मिन्नेव रूपे अहं न स्मरामि, तस्मिन्नेव रीत्या अहं न स्मरामि, परन्तु अहम् आख्यायिकाः श्रावयामि इति उक्त्वा आख्यायिकाः वदति। आख्यायिकाः कश्चित् संवादः वर्तते, सिद्ध-कश्यपसंवादः इति, काश्यपसंवादः इति एकः संवादः। अनन्तरं च ब्राह्मण-ब्राह्मणी द्वयोर्मध्ये संवादः। तर्वात् एवमेव अनन्तरं गुरुशिष्ययोः संवादः इत्येवम् आख्यायिकारूपेण सः वदति। तत्र अनेके विषयाः व्यामिश्रेणेव इति दृष्टवन्तः खलु। व्यामिश्रेण इव तत्र पश्यामः, परन्तु तत्रापि सः ग्रन्थः अपि पठनीयः एव। परन्तु बहवः जनाः लिखितवन्तः, प्रायः व्यासमहर्षिणा लिखिता नास्ति, अनुगीत अध्यायः लिखिताः न आसन्, परन्तु केनचित् प्रक्षिप्ता, प्रायः प्रक्षिप्ता इति अपि केचन लिखितवन्तः। वयं तद्विषये वयं इदानीं चर्चा मास्तु, परन्तु अनुगीता अपि अस्माभिः पठनीया एव। सः ग्रन्थः अपि पठनीयः ग्रन्थः एव। एवं करिष्ये वचनं तव। इदानीं श्रीकृष्णः वदति अहं तव वचनं करिष्ये, श्रीकृष्णः न, अर्जुनः वदति अहं तव वचनं करिष्ये। धर्माधर्मविषये चिन्ता इदानीं नास्ति एव। यद्यत् अहं करोमि तत्र तत्कर्म तत् सर्वमपि अकर्म इति ज्ञात्वा इदानीं कर्माणि करोति। सञ्जय उवाच। अनन्तरश्लोकं पठतु श्रीनिवास। तथैव आचार्य। इत्यहं वासुदेवस्य। सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषम् अद्भुतं रोमहर्षणम्। कृतम् इति अहं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् अश्रौषम् अद्भुतं रोमहर्षणम्। रोमहर्षणम् इति एक एव शब्दः। रोमहर्षणम् इत्युक्ते रोमाणि हर्षयति इति। रोमाणि हर्षयति। रोमाणि, रोम इति नपुंसकलिङ्गशब्दः। रोमाणि हर्षयति। कः किं हर्षयति? अयं संवादः, अयं कृष्णार्जुनयोः संवादः रोमहर्षणमिति, अद्भुतमिति, संवादम् इमम् अश्रौषम् अद्भुतं रोमहर्षणम्। अद्भुतं रोमहर्षणं संवादम् इति सर्वे शब्दाः द्वितीया एकवचने सन्ति। संवादं, संवादः इति पुंलिङ्गशब्दः खलु। अहं संवादम् अश्रौषम्, इमं संवादम् अहम् अश्रौषम्। कीदृशं संवादम् इत्युक्ते अद्भुतं रोमहर्षणं संवादम्। संवादः अद्भुतः रोमहर्षणः इति शब्दः खलु। एवम् इति अहं वासुदेवस्य। वासुदेवः कः? इदानीं सञ्जयः वदति। इदानीं सञ्जयस्य वचनानि कं प्रति? धृतराष्ट्रं प्रति। धृतराष्ट्रम् उद्दिश्य एव वदति खलु। धृतराष्ट्रं साक्षात् सञ्जयः श्रुतवान्, इदानीं धृतराष्ट्राय श्रावयति।
अयं संवादः मया श्रुतः, अयं संवादः मया श्रुतः इति सम्पूर्णरीत्या यथावत् वदति इति अहं वासुदेवस्य, वासुदेवः इत्युक्ते व्याख्यायां किं पश्यामः इत्युक्ते आनन्दगिरिव्याख्यायां सर्वज्ञस्य सर्वेश्वरस्य, वासुदेवः इत्युक्ते वसन्ति जगन्ति अस्मिन् इति खलु, अथवा सर्वेषु भूतेषु वसति इति वासुदेवः खलु। वासुदेवस्य साक्षात् वासुदेवेन उक्तः उपदेशः। पार्थस्य च, पार्थः कीदृशः? महात्मा, महात्मनः इति षष्ठी एकवचनं, महात्मनः महात्मनः वासुदेवस्य च संवादम् अहं श्रुतवान् इति। महात्मा, महात्मा इत्युक्ते महान् आत्मा यस्य सः इति। अत्रापि आनन्दगिरिव्याख्यायां लिखन्ति ते टीकायाम् अक्षुद्रबुद्धिः इति। अक्षुद्रबुद्धिः अर्थात् क्षुद्रबुद्धि, क्षुद्र इत्युक्ते नीचः पामरः इति खलु। अक्षुद्रबुद्धिः अर्थात् उदात्तबुद्धिः। आर्जव, अर्जुनः इत्युक्ते एव आर्जवं, तत्र अर्जुने किं दृष्टम् इत्युक्ते श्रद्धा आर्जवम् इत्यादि गुणाः तस्मिन् वर्तन्ते खलु। एवं तथैव सर्व अधिकारिगुणसम्पन्नः इत्यपि ते लिखन्ति आनन्दगिरि। सर्व अधिकारिगुणाः, सर्व अधिकारिगुणसम्पन्नः अर्थात् अधिकारी कथं भवेत् इति, अधिकारिगुणाः तत्र शास्त्रेषु वर्णिताः खलु। ते गुणाः सर्वेपि अर्जुने सन्ति इति। अर्जुनः गुणसम्पन्नः, तादृशैः गुणैः सम्पन्नः इति, सर्व अधिकारिगुणसम्पन्नः इति। एवं पार्थस्य च महात्मनः संवादम् इत्युक्ते, संवादः इत्युक्ते गुरुशिष्ययोर्मध्ये यत् भाषणं भवति तत् संवादः इति कथ्यते। वाद जल्प वितण्ड इति शब्दाः सन्ति खलु। वादः इत्युक्ते द्वयोर्मध्ये वा बहूनां मध्ये वा सत्यस्य शोधनार्थं यः वादः भवति। सर्वे जनाः यथा ब्रेन् स्टार्मिङ्ग् इति कुर्वन्ति खलु, एवमेव वादः इत्युक्ते सत्यस्य शोधनार्थं बहवः जनाः वा जनद्वयं वा सम्भाषणं कुर्वन्ति। तादृशसंवादः वादः इति। जल्पः इत्युक्ते अहं मम वादमेव स्थापयितुम् इच्छामि जल्पः इति, अन्यस्य वादं खण्डयितुम् इच्छामि इति। वितण्ड इत्युक्ते मम वादः एव नास्ति परन्तु अन्यस्य वादं खण्डयितुम् इच्छामि, एवं वितण्ड इति। परन्तु संवादः एवं न भवति, प्रश्न-प्रतिवचनरूपं भवति। प्रश्न-प्रतिवचनरूपं भवति। गुरुशिष्ययोर्मध्ये संवादः एवं, गुरुशिष्ययोर्मध्ये अथवा पिता पुत्रविषये वा यः कश्चित् गुरुशिष्ययोः मध्ये कदाचित् पुत्रः ज्ञानवान् भवति, पिता प्रायः ज्ञानवान् न भवति, एवमपि भवति खलु। एवं गुरुशिष्ययोर्मध्ये सम्भाषणं तदेव संवादः इति। संवादमिम् अश्रौषम् इत्युक्ते अहं श्रुतवान् इति। अद्भुतम्, अद्भुतं कीदृशम्? अत्यन्तम् आश्चर्यकरम्, अत्यन्तम् आश्चर्यकरम्, अद्भुतं। कथं, कस्मात् कारणात् इत्युक्ते अर्जुनस्य प्रश्नः पुण्यपापविषये आसीत्, परन्तु श्रीकृष्णस्य समाधानं कीदृशमासीत् इत्युक्ते न केवलं पुण्यपापविषये अपि तु मोक्षविषये अपि, मोक्षपर्यन्तं सः उक्तवान्। अर्जुनः सामान्यप्रश्नः, मम बान्धवाः एते, तेषां हरणेन अहं पापं प्राप्स्यामि वा इति तस्य प्रश्नः आसीत्। परन्तु तत् सर्वमपि एकं बिग् पिक्चर् इति वदामः खलु, तत्र सम्पूर्णं तत्र प्रणाली, अस्माकं कर्मप्रणाली कीदृशी वर्तते इति, कर्म ज्ञानम् इत्यादि, कर्म उपासना भक्तिः ज्ञानम् इत्यादि सर्वा प्रणाली श्रीकृष्णेन दर्शिता अस्ति। कर्म कथं करणीयं, कर्मकरणे अपि मोक्षाय अधिकारी अथवा ज्ञानमार्गे स्थातुम् अधिकारी कथं भवेत्, तत् मनसि निधाय कर्म करणीयम् इत्येवम् उक्तं खलु। अद्भुतम्। अनन्तरं च रोमहर्षणं, रोमाञ्चनम् इति शब्दः वर्तते। रोमाञ्च इत्युक्ते रोमाणि उत्तिष्ठन्ति, रोमाणि सर्वदा किं भवन्ति, रोमाणि सर्वाण्यपि नीचैः, तत्र नीचैः एव भवन्ति। परन्तु यदा वयं किमपि महान् हर्षः जायते मनसि, तदानीं रोमहर्षश्च जायते। रोमहर्षः इत्युक्ते रोमाणि सर्वाण्यपि उत्तिष्ठन्ति
एवं रोमकूपाभ्यां अथवा रोमकूपेभ्यः उत्तिष्ठन्ति इति। एवं लोमहर्षणः इति कश्चित् महर्षिः अपि वर्तते खलु। लोमहर्षणः इति कश्चित् पौराणिकः सूतपौराणिकः इति वदामः खलु। तस्य तस्य पुत्रस्य नाम वा लोमहर्षणः इति महाभारते प्रारम्भे एव वर्तते लोमहर्षणः इति। रोमहर्षणः एक एव। अयं संवादः रोमहर्षणः संवादः अथवा लोमहर्षणः संवादः तं संवादम् अहम् अश्रौषम् इति यत्र विषयः। कस्मात् कारणात् अद्भुतम् इत्युक्ते न केवलं प्रवृत्तिधर्मः उक्तः, अपि तु प्रवृत्तिधर्मः निवृत्तिधर्मस्य मार्गं कथं भवति इत्यपि उक्तम्। अत एव ज्ञानी भूत्वा कर्माणि करोति इदानीम् अर्जुनः इति अत्र व्याख्याताराः वदन्ति। अनन्तरश्लोकं वदतु श्रीनिवास। व्यासप्रसादात्। तदेव आचार्य। व्यासप्रसादात् श्रुत्वान् इमं गुह्यमहं परम् योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम्। व्यासप्रसादात् श्रुतवान्। अत्र व्यासप्रसादात् इत्युक्ते व्यासस्य प्रसादात्, व्यासस्य अनुग्रहेण, भगवतः व्यासस्य अनुग्रहेण इति। व्यासः इत्युक्ते कः? प्रथमं पदविभागं पश्यामः। व्यासप्रसादात् श्रुतवान् एतत् इमम् इत्यपि पाठान्तरं वर्तते। इमं गुह्यं गुह्यतरं परम् इति वा किमपि तव भवतः पुस्तके किमस्ति श्रीनिवास? इमम् इति वर्तते वा एतत् इति वर्तते वा? व्यासप्रसादात् इमं श्रुतवान्। इमं गुह्यमहं परम्। इमं गुह्यमहं परम्। श्रीशङ्कराचार्याः इमं गुह्यमहं परम् इत्येव स्वीकृत्य भाष्यं कृतवन्तः। परन्तु मम पुस्तके एतत् गुह्यमहं परम् इति वर्तते। अन्ये व्याख्याकाराः एतत् इत्येव लिखितवन्तः। मम पुस्तके एवमस्ति इति कारणात् अहम् एतत् इति पठामि। एतत् इति नपुंसकलिङ्गशब्दः। इमम् इति वदामः चेत् तत्र किं योगशब्देन योजनीयः। योगः इति पुंलिङ्गशब्दः। अतः इमं योगं श्रुतवान् इति योजनीयः। एतत् इति लिखितं चेत् परम्, अहं गुह्यं परम् इति तत्र तत् स्वीकर्तुं शक्यते। एवं व्यासप्रसादात् अहं श्रुतवान् एतत् अथवा इमं गुह्यं। गुह्यशब्दस्य अर्थं वयं जानीमः। गुह्यम् इत्युक्ते रक्षणीयं, गोपनीयं। रक्षणीयं कथं रक्षणीयं? यः अधिकारी भवति तस्मै विद्या दातव्या। अनधिकारी भवति चेत्, अशुश्रूषुः भवति चेत्, असूयुः भवति चेत् तस्मै विद्या न दातव्या इति वयं दृष्टवन्तः। एवं सम्यक् गोपनीयम्। अहं परम् इत्युक्ते उत्कृष्टम्। उत्कृष्टः योगः अथवा उत्कृष्टं योगम् अहं श्रुतवान् इति। परं कथम् उत्कृष्टं? साक्षात् मोक्षकारणात्। मोक्षपर्यन्तं श्रीकृष्णः उक्तवान्। साक्षात् मोक्षसाधनं भवति यत् श्रीकृष्णेन उक्तं तत्सर्वमपि मोक्षसाधनमस्ति इति। एवं योगं योगेश्वरात्। योगः शब्देन योगशब्दस्य अर्थः कः? युज्यते अनेन इति योगः खलु। युज्यते भगवता सह जीवैश्वर्ययोः ऐक्यं वदति, जीवेश्वरयोः ऐक्यं वदति, जीवपरमात्मनोः ऐक्यं वदति इति। योगम् अनेके तस्मात् कारणात् तथा अनेके उपायाः उक्ताः खलु। योगः इति शब्देन उपायः इत्यपि अर्थः वर्तते खलु। उपायः कस्य उपायः इत्युक्ते भगवता सह ऐक्यं प्राप्तुम् उपायः इति। एवमेव उपायाः के इत्युक्ते कर्मयोगः, आत्मसंयमयोगः, ध्यानयोगः इत्यादि सर्वे योगाः उक्ताः खलु। ते सर्वेपि अहं तान् सर्वान् योगान् समीकृत्य योगम् इति एकेन शब्देन अत्र उक्तमस्ति। योगं योगेश्वरात् कृष्णात्। श्रीकृष्णः कीदृशः इत्युक्ते योगेश्वरः, सर्वेषां योगानाम् ईश्वरः इति। सर्वेषां योगानाम् ईश्वरः अर्थात् सर्वेषां योगानां फलदाता। कर्मयोगस्यापि फलदाता, ध्यानयोगस्य फलदाता, एवमेव आत्मसंयमयोगस्यापि फलदाता, सर्वेषां योगानां फलदाता इत्येव। योगं योगेश्वरात् कृष्णात् अर्थात् साक्षात् भगवता एव उक्तमिति। साक्षात् भगवता
उक्तम् इति कस्मै वदति? धृतराष्ट्राय वदति सञ्जयः। अर्थात् धृतराष्ट्रः यदि श्रद्धावान् भवति चेत्, धृतराष्ट्रस्य यदि मतिः सम्यक् अस्ति चेत्, सः अपि तेनापि ज्ञातव्यमस्ति, ओ भगवतः सन्देशः एवम् अस्ति इति धृतराष्ट्रेण चिन्तनीयमस्ति। परन्तु धृतराष्ट्रः एवं न चिन्तयति। धृतराष्ट्रः यद्यपि श्रीकृष्णस्य सन्देशं श्रुतवान्, भगवद्गीतां सम्पूर्णरीत्या श्रुतवान्, तथापि धृतराष्ट्रस्य मनसि न कश्चित् किं वक्तुं शक्यते, न कश्चित् विकारः इति न, बुद्धेः प्रजननं न भवति। तस्य यथा अर्जुनस्य मनसि मोहः नष्टः आसीत्, एवं धृतराष्ट्रस्य मनसि मोहः न नष्टः भवति। धृतराष्ट्रः एवमेव अहमपि धर्ममार्गे स्थितोऽस्मि, मम पुत्राः अपि धर्ममार्गे स्थिताः सर्वे इत्येवं तस्य मनसि वर्तते। एवं यद्यपि सञ्जयः स्मारयति, भगवतः सन्देशः एवमस्ति इति यद्यपि स्मारयति, तथापि अयं महाशयः धृतराष्ट्रः श्रोतुं नेच्छति इति। योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं साक्षात् वदति, न तु कर्णाकर्णिकया अथवा परम्परया। श्रीकृष्ण कस्मैचित् उक्तवान्, सः अन्यस्मै उक्तवान्, सः अन्यस्मै उक्तवान् इति न, परम्परया न श्रुतवान् अहं, परन्तु साक्षात् श्रुतवान् अस्मि। कथयतः इति षष्ठी एकवचनमेव, कथयन् शब्दस्य श्रीकृष्णः कथयन् आसीत्, अहं श्रुतवान् इति। कथयतः स्वयं कथयतः, श्रीकृष्णः स्वयम् एवम् उक्तवान्, अहं साक्षात् यथा सः कथयन् आसीत् तथा एव, तदा यदा सः कथयन् आसीत् तदा अहं साक्षात् शृण्वन् आसम् इति। सः कथयन् आसीत्, अहं शृण्वन् आसम्, साक्षात् श्रुतवान् अस्मि इति। साक्षात् कथयतः स्वयं, सर्वेषां योगानाम् ईश्वरः इत्यत्रापि पश्य मे योगमैश्वरम् इत्यपि एकादशाध्याये वर्तते। एकादशाध्याये श्लोकः वर्तते, अष्टमश्लोक, एकादशाध्यायस्य अष्टमश्लोके पश्य मे योगमैश्वरम् इति। दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् इति वाक्यं वर्तते खलु। तदपि अत्र चिन्तनीयं। योगम् ऐश्वरं, विश्वरूपदर्शन योगे अयं श्लोकः, तत् वयं दृष्टवन्तः। व्यासप्रसादात् सञ्जयः श्रुतवान्, व्यासस्य कृपया, व्यासेन वरं दत्तमासीत् खलु। वरं दत्तं वा, वरः दत्तः वा, वरः दत्तः, तेन कारणेन सञ्जयः श्रुतवान् आसीत् इति। सञ्जयः अपि श्रीकृष्णार्जुनयोः संवादः श्रुतवान् आसीत् इति। अत्र विरमामः। त्रयः श्लोकाः अवशिष्टाः। त्रीन् श्लोकानपि अग्रिम कक्षायां पठित्वा अनन्तरं वयं अध्यायस्य सिंहावलोकनं कुर्मः अनन्तरम्। अत्र एतावत्पर्यन्तं कश्चित् सन्देहः वर्तते वा? धन्यवादः आचार्य। सन्देहः नास्ति आचार्य। तर्हि इदानीं विरमामः। हरिः ओम् तत्सत्।